भगवान् श्री सत्यसाई सहस्रनाम स्तोत्रारम्भः। ॐ श्री सत्यसाई परब्रह्मणे नमः। ॐ श्री सत्यसाईश्वरो देवः धर्मसंरक्षणोद्भवः अखिलेश्वरो अखिलाधारः अद्भुतोद्भुत वृत्तवान् अष्टसिद्धिप्रदो देवः आत्मानन्दप्रदायकः आर्तिहरो आदिशक्ति अग्रगण्यो धुरन्धरः आत्मरूपो अजेयात्मा विश्ववन्द्यो जगद्गुरुः आर्तत्राणो अचिन्त्यात्मा विश्वात्मा देवपुङ्गवः आद्यन्तरहितो सायि आशापाशविनाशकः अचञ्चलो ज्योतिरूप अच्युतो अनुरूपवान् अप्रमेयो अदृश्यात्मा अतुलोद्भुत विग्रहः अमरो अमराधीश अभेदानन्दप्रदायकः अमृतो अमृताकार अरविन्दोक्षो अरिन्दमः अव्यक्तो व्यक्तसायीश आर्तरक्षणतत्परः आत्मतत्त्वोपदेशकः साक्षादाश्रितवत्सलः आदिदेवो सर्वशक्तभक्तरक्षणतत्परः आनन्दभरितो सायि आपद्बान्धुदयानिधिः इन्द्रभोगप्रदो देवः यक्षगन्धर्वसेवितः ईति भीतिहरो देवः ईशानो ईप्सितार्ददः ईश्वरो इष्टदो शम्भुः ईशनत्रयवर्जितः ईश्वराम्बसुतो सायि इष्टेष्टवरदायकः उरगादिप्रियो देवः कालकर्ता कलाप्रियः उपदेष्टा परमोदारः उदारचरितोत्तमः उद्दामो उपमातीतः ऊर्जितो ऊर्जपालकः ओङ्काररूपो सायीश ओङ्कारप्रियशङ्करः ओङ्कारनिलयो देवः ओङ्कारस्तुतवैभवः ऋणत्रयहरो देवः ऋषिदैवगणैस्तुतः ऋजमार्गो ऋजकरः ऋजुमार्गोपदेशकः एकान्तप्रियो देवः शान्तिसाधनतत्परः ऐश्वर्यसिद्धिदे देवः औदार्यगुणसंयुतः कर्मयोगी कर्मकुशलः कलिकल्मषनाशकः कलानिधिः कलाधारो कलितापहरो हरः कवीनां कविः सायीशः केशवो करुणाकरः कामरूपो कामहरः कालदर्पहरो शिवः कुबेरोदनाध्यक्ष कामक्रोधविनाशकः कृपानिधिः कोमलाङ्गः कालातीतो महेश्वरः कालभैरवो स्रष्टा त्रिकूटस्थो कृपानिधिः कृतज्ञो पापविध्वंसी गोकर्णेशो महेश्वरः कोमलो कोमलाकारः कोटिसूर्यसमप्रभः कैलासपतिर्देवः ताण्डवप्रियशङ्करः गम्भीरो गगनान्तस्थः गङ्गाधरो गिरिधरः गुणातीतो गुणनिधिः षाड्गुण्यपरिपूरकः गीतामृतप्रदो देवः गोविन्दगुणसम्भवः गायत्रीजपसंसेव्य जपध्यानोपदेशकः गोपालो गोपतिज्जेता गीर्वाणगणनपूजितः चतुष्षष्टिकलाकारो चतुर्वेदैः स्तुतप्रभुः चैतन्यो सच्चिदानन्दः चतुरो चातुरादायकः चारुशीलो चारुरूपः चारुचन्द्रकलाधरः चन्द्रविभो चारुकर्णः चारुवृत्तसमन्वितः चिदम्बरेशो चिदानन्दः चिन्मयोऽनन्तवैभवः चित्रावतीतीरवासो जटाधारी महेश्वरः चित्रप्रमहरो देवः प्रशान्तिनिलयेश्वरः जगन्मयो जगन्नाथः जगन्मोहनाकारकः जयप्रदो जाड्यहरः जन्म निबहनः जगदीशो सृष्टिकरः जनजागृतिदायकः जरामरणवर्जितो देवः जगत्पतिः जितेन्द्रियः जीवाधारो जीवरूप जनाश्रय जनार्दनः ज्योतिर्मयो ज्योतिर्लिङ्ग आत्मज्योतिर्महानधिः तापत्रयहरो देवः तापसानां गतिप्रदः त्रिगुणात्मा त्रिकालज्ञ त्रिमूर्ति त्रिदशेश्वरः त्रिलोकात्मा त्रिलोकेशः त्रिविक्रमः दयागणः दानशूरो दानशील दानधर्मपरायणः दिव्यस्वरूपो दीनबन्धु दीनसन्तापहारकः दीनपालो दीर्घदृष्टि दीर्घवृत्तो दयामयः देवपरात्परो देव दैवज्ञो दैत्यनाशकः द्वारकामायि निलयो धर्मक्षेत्रविहारकः दुःस्वप्नविध्वंसको देव दृढव्रतो दिगम्बरः दुर्लभो दुर्गमो दार्घ्य वेदवेदाङ्गसंस्तुतः सर्वधर्मप्रियकरः धर्मेश्वर दयापरः नटराजो नटवरः नाट्यशास्त्रविशारदः नारायणो नराकार मधुरो मदनाशकः नारसिंहो नादबिन्दुः शेषसायि हिरण्मयः नादस्वरूपो नादकरः नानारूपधरोहरः निगमस्तुतसायीशा नित्यशुद्धो वरा। प्रदः नित्यानन्दो नित्यतृप्त निराकारो निरञ्जनः नित्योत्सवो नित्यमूर्तिर्निरवद्यो बुधप्रियः निराश्रयो नारसरहितः निर्मलो निर्मलात्मकः निर्विकल्पो निराबाध निर्गुणो निरुपद्रवः निष्प्रपञ्चो निर्विकारः निस्सङ्गो देवपुङ्गवः नीलग्रीवो नीरजाक्ष नानाभाषविशारदः पण्डितो पण्डितश्रेष्ठः भवरोगहरोऽभिषक् परब्रह्मो पशुपतिः परतीश्वरमहेश्वरः परमात्मा पराप्रज्ञो परमानन्ददायकः पराशक्तिः परञ्ज्योतिः पापारण्यदावानलः पञ्चाक्षरो पवित्रात्मा सायिनाथ पुरातनः श्रेयो वहो ज्ञानचक्षुः समस्तपरिपालकः पवनो पावनो भोक्ता पुण्या पुण्यफलप्रदः परमानन्दो परातत्त्वः सर्वपापक्षयकरः पुराणपुरुषो देव पञ्चतत्त्वविशारदः प्रकाशो प्रग्रहो सायि प्रत्यक्षो प्रणवाक्षरः प्रधानो प्रेरको सायि प्रीतो प्रीतवर्धकः प्रशान्तरूपो सर्वज्ञ शान्तिसौख्यप्रदायकः प्रसादो सुप्रसन्न प्रसन्न परमेश्वरः प्रेमरूपो प्रेमपूर्ण सत्यप्रेमप्रदायकः प्रेमात्मा प्रेमसम्पूज्य प्रेमबीजजगत्प्रभुः प्रेममूर्तिप्रेमनिधि विश्वप्रेमसमन्वितः ब्रह्मानन्दो ब्रह्मरूप ब्रह्मज्ञानोपदेशकः ब्रह्मचारी बुधश्रेष्ठ भक्ताभीष्ट फलप्रदः बृहद्भावनारूपः ब्रह्मेश हरिरूपवान् भक्तिवश्यो भाववेद्य भक्तिदो भक्तिवर्तकः भक्तिमुक्तिप्रदो देव भक्तमानसमन्दिरः भक्तजन्ममन्दाराश्च भक्तसायुज्यदायकः भस्मप्रियो भस्मदाता भस्मसृष्टिकरोकरः सुप्रीतो भक्तवरदः महीधरो गुणनायः भवतापहरो देवः भवबन्धविदूरकः भव्यो भागवतो देवः भानुमण्डलमज्जकः भूतकृत् भुवनाधारः भार्गवो भीमसुन्दरः भाग्यप्रदो भाग्यबन्धुभूषणो भासुरेक्षणः बन्धुरो भुवनश्रेष्ठ भयकृद्भयनाशकः पीताम्बरो पर्तिवासलिङ्गमूर्तिप्रदर्शकः फालनेत्रो पिनाकधरो कैलासाचलसञ्चारः त्रिपुरारी पार्वतीश गहनो फणिभूषणः दामोदरो दानवारि दुःखदारिद्र्यनाशकः शूलायुधो त्रिलोकेश त्र्यम्बको त्रिगुणेश्वरः भाग्यादिचन्द्रमो देव भारद्वाजकुलोद्भवः भक्तवत्सलो भक्तिसन्तुष्टभक्तभाव्यैकदायकः बहुरूपो विश्वरूप विश्वाधारो जगत्पतिः मङ्गलो मङ्गलाकारः मदनो मधुसूदनः मनोहरो महातेज महासत्त्वो महामकः महावीर्यो महारूप वर्णाश्रमविधायकः मन्दस्मितो मधुरवाची मनो वाचामगोचरः मन्त्रप्रियो मन्त्ररूप सर्वमन्त्रविशारदः मन्त्रसारो तन्त्रसार सतावर्तो महीधरः महानीयो महादेव महादंशो महाक्रमः मातापिता गुरुदेवः मायातीतः महेश्वरः मोक्षदो मुक्तिरूपेश महामाया विनाशकः यज्ञप्रियो यज्ञपतिः यज्ञसंरक्षणोद्भवः यज्ञेश्वरो यज्ञपुरुष यशस्वी फलदायकः योगिवन्द्यो योगवेता योगक्षेमविचन्तकः योग्यो योगपतिदेवः यक्षकिन्नरसंस्तुतः रमणीयो साई कृष्ण रागद्वेषविवर्जितः राजीवलोचनो देवः रामो रविकुलोद्भवः रङ्गनाथो साई रङ्ग युगधर्मप्रवर्तकः रागप्रियो रुद्रशक्तिरुद्रो हरिभयङ्करः लिङ्गेश्वरो लिङ्गरूप लीलामानुषविग्रहः लिङ्गोद्भवकरो देव लोकसंरक्षरेश्वरः लोकनाथो लोकबन्धः लीलानाटकमानुषः लोकपूज्यो विश्वशक्ति लोकशोकविनाशकः लोकसंस्कृतचारित्रो नित्यानन्दो सुवीक्षणः वरेण्यो वरदो साई वन्द्यो वरगुणान्वितः वामनो वामनाकार वाचस्पतिविचेतनः वरिष्ठो विदेहसञ्चारी सर्वविद्यामनोहरः विघ्नेश्वरो विघ्नहरः विद्याधारो विनायकः विनुतो विनुताकारः विबुधो विबुधप्रियः विबुधाश्रयो वेदषष्ठः स्वस्तिरो स्वस्तिवर्धकः विशालाक्षो विरूपाक्ष विशिष्टो विनायकः विश्वम्बरो कपर्दी च विश्वमङ्गलसिद्धिदः व्यक्तिवेदो साई वेदः व्यापको शत्रुमर्दनः। विष्णुर्नारायणो साई रामो धर्म धुरन्धरः विद्याधरो वेदपुरुषवृत्तिसंस्कारदायकः वेदात्मा वेदवेदाङ्गः वेदसारो विधिप्रियः वेदविद्वेदसंसेव्यः वेदशास्त्रगणैः शक्तिप्रदो शक्तिधरः शरण्यो शरणप्रियः शरणो शत्रुसंहारी शत्रु शस्त्रविमर्दनः शाश्वतो शिवशक्तिश शुभ्रो वैशुद्धशाशवः शान्तिदाता नित्यशान्तो शुद्धसुज्ञानबोधकः शून्यमण्डलमध्यस्थो शुद्धाचारप्रियप्रभुः शुभो शुभकरो शेष शुभाङ्गो शुभमङ्गलः शिष्टश्रेण्यो शिष्टपाल इष्टदो तुष्टिदायकः शुद्धसत्त्वो शुद्धरूपः शुद्धज्ञाननिधिगुरुः शोभनो शुभगो साई श्यामो श्यामसुन्दरः सञ्जयो सुहृतस्वस्थ योगीशोरविलोचनः शिरिडीशो शिरिडीवासः शिष्टो शिष्टजनाश्रयः पर्तिविहारी साई कृष्ण परब्रह्मगुणालयः क्षयवृद्धिविनिर्मुक्तो क्षेत्रपालसमहितः श्यामहरो क्षिप्र वरदः क्षेत्रज्ञो कामवर्जितः क्षेमदो श्रीकरो साई सुकलागमसंस्तुतः सत्यप्रियो सत्यरूप सत्यसुन्दरविक्रमः सत्यनारायणो साई विष्णु सद्गतिदायकः सत्यव्रतो सत्यरूप सत्यधर्मपरायणः सत्यसन्धो सत्यसङ्कल्प सत्यज्ञोयोस्पताङ्गुरुः सत्यस्वरूपो सत्यभावो सत्यानन्दपरायकः सनातनो साईनाथः सनातनगुणालयः सनातनसारथिदेवः सर्वसङ्कल्पसिद्धिदः सकलागमसन्दोह वन्दितश्रीपदाम्बुज सत्यवाक्यो राजराजः अन्नदाता उमाप्रियः बदरी केदारनिलयो साई तिरुपतेश्वरः सर्वमङ्गलकरुं देवदीक्षितो दैत्यनाशकः सर्वाधारो शास्त्ररूप सर्वशास्त्रविशारदः समर्थो समतादृष्टिः सर्वलोकहितकरः सनकादिमुनिर्वन्द्यो विष्कलङ्को महागणः समरसो सामरस्य सर्वविद्यादिभूषणः सर्वसङ्गपरित्यागी साधुसज्जनपोषकः सुन्दरो सान्द्रकरुणः नित्यानन्दो सुदर्शनः सामगानप्रियो देवः सामगानविशारदः सव्यापसव्यमार्गस्थः समाधानी सुवीक्षणः सर्वेश्वरो सर्वदेव धर्माधारोपतां प्रियः संवर्धको संवर्रहितो सङ्गी सङ्गवतां श्रियः सिद्धेश्वरो सिद्धिरूपः गुप्तचक्रगदाधरः सोमप्पो सुकृतो सूरि नीरजाक्षो सुराधिपः सुकुमारो सदाचारी रोचको साधुपोषकः सुप्रसादो स्वप्रकाश नियमो नित्यपावनः हिरण्यगर्भो नादब्रह्म सर्वदेवमयो गुरुः अविनाशी आश्रमस्थ महेशो सर्वपूजितः प्रतिष्ठात्मा रमणः सुगुणो गणपूजितः महीधरो दीनबन्धुः भर्ता कृपाकरः त्रेतायुगे रामरूपद्वापरे यदुनन्दनः कलौ युगे सायुरूपः युगकर्ता युगेश्वरः मनुवंशप्रियो देव मानुषीं तनुमाश्रितः न वरो वरदाः वरदः देवासुरगणाश्रयः सर्वरोगक्षयकरो सर्वदोषविदूरकः ज्ञानस्वरूपः ज्ञानमूर्ति ज्ञानवैराग्यदायकः ज्ञानगम्यो ज्ञानचक्षु ज्ञानमार्गप्रदर्शकः ज्ञानोश्वर ज्ञानदेव विज्ञानो ज्ञानबोधकः श्रीशैलवासो लिङ्गरूप वेङ्कटेशो विचक्षणः क्षीराब्धिनिलयो देव श्रीनिवास जगत्प्रभुः व्रताधिपो परब्रह्म वीरजो निर्मजोमरः देवतात्मा देवदेव नियमाचारपोषकः विश्वदेवो ललाटाक्ष श्रीधरो देवस्तुतः गुहः शान्तो निजः सर्गो सर्वशक्तिसमन्वितः देवासुरेश्वरो धन्य देवासुरगणेश्वरः व्यासो विस्तरो वाग्मी पक्षो मासत्तिप्रभुः ऋतुः संवत्सरो हेति लवमात्रस्तु विस्तरः सिद्धिद्वारो ज्ञानसार मोक्षद्वारो त्रिविष्टवः चराचरात्मा सर्वात्मा परमात्मा प्रतिपवान् पद्मगर्भो ब्रह्मगर्भ महागर्भो कलानिधिः मत्स्यो कूर्मो वटो वृक्षस्वरूपश्च मनोजवः लिङ्गाध्यक्षो सुराध्यक्ष जीजाध्यक्षो दिशाम्पतिः। निशाकरो वशकरः दम्भो दमयतां वरः। चक्रधारी लोकचक्रः विश्वभ्रमणकारकः सुमनो समरसन्नाह महस्सेनु प्रजाधिपः। नन्दीश्वरो नन्दसुतो गोपालो गोकुलोद्भवः। विचारे लोकसञ्चारी ब्रह्मचारी जनार्दनः। निमित्तो नियमो नेता मृगुमार्गो हुतासनः। नक्षत्रो विग्रहो बुद्धिः प्रग्रहो त्रिदशेश्वरः। व्याप्तो सुशरणो शून्यशिखज्वाली जलाधिपः। परीक्षको सहृदयो महोत्साहो महोदयः। प्रवीणो निपुणो अभिज्ञनिष्णातो हृष्टमानसः। नीलकण्ठो नेत्रदानी सर्वमतसम्मतः। पूज्यो पूर्वजो पुण्यकर्मो कर्मरतप्रभुः। महानुभावो ख्यातवृत्त लक्ष्मी दुर्गा सरस्वती। नानारूपधरो साई शिर्डी देवो द्युतिधरः। धर्मस्थलेशो मञ्जुनाथ उडुपीपुरगिरिधरः। पळनि गिरिशो स्कन्ददेवः रञ्जको रूपदायकः। ऊर्ध्वरेता ऊर्ध्वलिङ्गः चारुरूपः सुलक्षणः। अजो जैतहरो धीरः मारवैरिः गुणाकरः। कालयोगी कालमेघः महानादो महाविभुः। बहुभूतो बहुधरः दक्षयज्ञविनाशकः। पद्मनाभो पद्मपादः विविधाकारशोभितः। प्रजापतिः विश्वबाहुः सर्वसाधु निषेवितः। सात्विको सत्त्वसम्पूर्णः श्रीलव्रतां प्रियः। सर्वसिद्धिप्रदो देवः सर्वपापविनाशकः। बलो बलवतां श्रेष्ठः सुमुखो नन्दिवाहनः। सङ्ग्रहो निग्रहकर्ता सर्वदः सर्वतोमुखः। महावेगो महिमात्मा मनोवाचामगोचरः। वज्रबाहु वज्रमूर्ति वज्रे मूर्तिप्रदर्शनः। पितामह पितृरूप महालिङ्गो महारुचिः। कृपावन्तो कृपानेत्र कृपापूर्णो कृपेक्षणः। प्रसन्नो प्रत्ययो बुद्धिः सर्वो शिवोद्रुवः। कलाकरो देवसिंह राजवंशविशोभितः। अभिरामो रामलिङ्ग गौरीशो डमरुद्धरः। शूलायुधो अग्निनेत्र चक्री चन्द्रनिभेक्षणः। चर्मवस्त्रो भस्मलिप्तो चण्डीशो भुवनोत्तमः। अग्रपूज्यो अग्रगण्यः शिशुपालविमर्दनः। मुरवैरी अगहरः शकटासुरभञ्जकः। शृङ्गी शृङ्गप्रियो देवः सतानन्दो धनुञ्जयः। नीरजो विरजो वेता वाणी वेणु विशारदः। देवासुरनिर्माता देवासुररक्षकः। गङ्गाधरो जाह्नवीश न्यायशीलो सुलोचनः। प्राणदो पुण्यरूपश्च प्रणवानन्ददायकः। रासप्रियो रुण्डमाल राजराजेश्वरो शिवः। सदानन्दो नादबिन्दुः वश्यो बाहुगुणाश्रयः। अनिरुद्धो रुद्ररूप रूढो रूढव्रतां प्रियः। रूपवेदसंरूप यानो यान नियन्त्रकः। यशस्वी सफलः साधु मोचको साधुवर्धनः। मेद्यो मेधको मेधा मृष्टो मुष्टिवतां प्रियः। मृडो मृगधराचिन्त्यः मृडानि पतिरिष्टदः। मूलमूर्तिमूलकर्ता मूलसंवर्धनप्रियः। करिराजेन्द्रवरदो शौरि सूरजनाश्रयः। परिष्करणो परिष्कर्तः परिवादनतत्परः। परिसङ्ख्या हरिहरः चक्रपाणिः युगाश्रयः। विश्वमङ्गलरूपेश विश्वमङ्गलकारकः। सुरोत्तमो हृषीकेश ज्ञानसिद्धिप्रदायकः। चित्रावती तीरवासो पर्तिब्रह्म सदाशिवः। सिद्धार्थो सङ्कटहरः सत्यन्तु शिवसुन्दरः। शाश्वतो शान्तिदा दाता च शुभाङ्गो धैर्यवर्धकः। शुद्धसत्त्वस्थितो देवः शुभवस्त्रो शुभङ्करः। श्रुतिस्मृतिसम्पन्ना च अभेदशिरिडीश्वरः। अर्धनारीश्वरो देव अनन्तनुतकीर्तनः। अनाथनाथो साईश कनकाम्बरशोभितः। सुदर्शनो विधाता च अव्ययो जगदादिजः। न्यायनेत्रो गुरुतमः श्रुतुपो पापवर्जितः। अप्रमत्तो प्रतिष्ठात्मा समयज्ञो परिग्रहः। महाकोशो स्वस्तिदाता वत्सलो भूरि दक्षिणः। विनयो विरामो वीरो विरामो प्रणवाक्षरः। शुभाङ्गो कुमुदो गोपः ज्योतिर्गणसुपूजितः। पूर्णो गण्यो प्रशान्तश्च प्रकाशात्मा प्रतिष्ठितः। वन्द्यो वश्यो सारसाक्ष मेघश्यामो मनुप्रियः। धनमाङ्गल्यधाता च धर्मस्थापनतत्परः। लावण्यलक्ष्मीरूपा च वासुप्रदो विचक्षणः। जगद्रक्ष जगत्साक्षी जगत्द्रष्टा जगत्पतिः जगत्सेव्यो जगन्नाथः वरशीलजवोत्सवः। विश्रुतात्मा जितामिश्र महातेजो जलाधरः जंगमो जगतां कीर्ति सर्वधर्म समन्वितः भुवनो परमात्मा च मुक्तानां परमांगतिः। एवं नाम सहस्राणि सत्यसाईं प्रकीर्तितम् इति श्री भगवान् श्री सत्यसाई सहस्रनाम स्तोत्रं सम्पूर्णम्। नामस्मरणं धन्योपायं नामस्मरणं मोक्षोपायं सद्गुरुचरणं भवभयहरणं शरणं शरणं साई चरणं शरणं शरणं साई शरणं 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 साई चरणं। ॐ शान्ति शान्ति शान्तिः।